येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवं यः कियत्पर्यन्तम् अभवत्? 1529 पूर्वभाषा संज्ञायां तिलयवाभ्यां 1529 असज्ञाः 1528. Okay. तर्हि तत्र व्रीहेः पुरोडाशे इति सूत्रम् अभवत् न असप्ज्ञायां तिलयवाभ्याम् इति सूत्रमपि जातम्। अस्तु अग्रे गच्छामः। तावत्पर्यन्तम् अभवत् किम् असप्ज्ञायां तिलयवाभ्याम् इति सूत्रपर्यन्तं यः अभवत्। अग्रिमं सूत्रमस्ति तालादिभ्यो अण् इति अग्रिमं सूत्रम्। तालादिभ्यो अण् इति अग्रिमं सूत्रमस्ति। तत्र तालादिगणः अस्ति। तालादिगणपठितशब्देभ्यः किं भवति? अण् प्रत्ययः भवति इत्याशयः। अण् प्रत्ययः भवति। तालादिभ्यो अण् इति सूत्रेण तत्र अनुवृत्तिः अस्ति। तालादिभ्यो अण् इत्यत्र के शब्दाः अवयवे इति अनुवर्तते। तदनन्तरं तस्य विकारः इति अनुवर्तते। पुनः अवयवे तस्य विकारः, अन्य सर्वं यथा पूर्वम् अधिकाराः तत्सर्वं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं सर्वं भवति। तत्सर्वं यथा पूर्वं भवति। तर्हि अण् प्रत्ययविधायकं सूत्रं तालादिगणपठितशब्देभ्यः तत्र किं भवति? अण् प्रत्ययः भवति। अन्यमयटोरपवादः इत्यपि उक्तम्। अन्यमयटोरपवादः इति तत्र अन्यमयटोरपवादः तत्र पूर्वमुक्तम् अन्यप्रत्ययस्य अनन्तरं मयट् प्रत्ययस्य च अपवादरूपेण अत्र अण् प्रत्ययः भवति इति विकारार्थे पूर्वोक्त अन्यप्रत्ययस्य तथा मयट् प्रत्ययस्य च एषः अपवादः अस्ति, प्रत्ययः अपवादः अस्ति। तत्र एकं गणसूत्रमपि अस्ति। तालात् धनुषि इति एकं गणसूत्रमपि अस्ति। तस्य एवमस्ति। तालशब्दात् धनुषर्थे धनुः इत्यर्थे एव एतद् भवति इति तालात् धनुषेति इति उक्तं। तालात् धनुषेति अर्थात् तालस्य विकारः इति धनुष् इति अर्थः यत्र वाच्यः भवति तत्र अयं नियमः इति गणसूत्रेण उच्यते। धनुषर्थवाच्यं धनुषर्थः यत्र वाच्यः भवति तत्र अण् प्रत्ययः भवति, अन्यत्र न भवति इति गणसूत्रेण एतस्य अर्थस्य नियमः क्रियते।
अत्र किञ्चित् किञ्चित् मर्यादितम् अस्ति। तर्हि एवमस्ति तालाद् तालाद् तालस्य विकारः इति अर्थः भवति। तालः इति वृक्षविशेषः, तेन एतत् धनुः निर्माणाय तस्य काष्ठस्य उपयोगं करोति। तर्हि तस्मिन् अर्थे इति तालादिभ्यः तालं धनुः इति उक्तम्। यदा तालेन निर्मितं धनुः इति, तालेन निर्मितं धनुः इति। तालं धनुः अन्यत् तालमयम् इति अस्ति। धनु अस्ति चेत् तालम् इति भवति, अण् प्रत्ययः भवति। अन्यत्र तु किं भवति, अन्यत्र तु मयड् प्रत्ययः भवितुम् अर्हति इत्यर्थः। तत्र एवं तत्र तस्य उदाहरणं पश्यतु, अत्र तालं धनुः इति अस्ति। तर्हि तालस्य विकारः इत्यर्थे अनेन सूत्रेण तालशब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भूत्वा तत्र तालाधनुषि इति गणसूत्रमपि अस्ति। वार्हिण, इन्द्रालिश, इन्द्रादृश, इन्द्रायुध, चय, श्यामाग, पीयूषा इत्यादि तत्र सूत्राणि, तत्र शब्दाः भवन्ति। ते सर्वे शब्दाः तत्र अस्मिन् गणे पठिताः शब्दाः भवन्ति। तर्हि अत्र वयं पश्यामः, अग्रे गच्छामः। तालमिति प्रक्रिया तु वक्तव्यं नास्ति, तालशब्दस्य तु अण् प्रत्ययान्तः भवति। तत्र अन्यत् तालमयम् इति अस्ति। यत्र धनुः अर्थः नास्ति, धनुषर्थवाच्यं नास्ति, तर्हि तत्र तु मयड् प्रत्ययः भवति। तदेव तालमयम् इति, मयड् प्रत्ययः भवति तालमयम्। तालस्य विकारः धनुः नास्ति चेत्, धनुः अस्ति चेत् तालम् इति अण् प्रत्ययः भवति। तत्र अपरः कश्चन शब्दः अस्ति तस्मिन् गणे, इन्द्रायुध इति एकः शब्दः। इन्द्रायुधम् इति शब्दः अस्ति, गणस्य शब्दः। इन्द्रायुधशब्दः, इन्द्रायुधं नाम वज्रः। इन्द्रायुधो नाम वज्रः। तर्हि इन्द्रायुधस्य विकारः अथवा अवयवः, इन्द्रायुधस्य विकारः अवयवः वा इत्यर्थे तत्र किं भवति, तत्र तस्मिन् अर्थे इन्द्रायुधशब्दादपि अण् प्रत्ययः भवति। इन्द्रायुध अण्ण अतिवृद्धि, अन्तिम अकारस्य लोपः भवति। तर्हि ऐन्द्रायुधम् इति शब्दः भवति। सुप्रत्यये अमादेशे पूर्वरूपे ऐन्द्रायुधम् इति रूपं भवति। तावदेव तत्र वक्तव्यमस्ति। जातरूपेभ्यः परिमाणे इति अग्रिमं सूत्रम्। जातरूपेभ्यः परिमाणे इति, जातरूपो नाम सुवर्णः। जातरूपशब्दस्य अर्थः अस्ति सुवर्णः। सुवर्णः इति जातरूपमित्युच्यते। तत्र किं भवति, अण् प्रत्ययविधायकं सूत्रम्। अण् प्रत्यय अण् इति अनुवर्तते, तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययपरश्च इत्यादि सर्वम् अत्र भवति। जातरूपेभ्यः परिमाणे इति अस्ति। जातरूपेभ्यः परिमाणे, तत्र जातरूपशब्दस्य तत्र किमस्ति, जातरूप इति बहुवचने दत्तमस्ति। जातरूपेभ्यः इति बहुवचनग्रहणेन तत्र किं स्वीकरणीयं, स्वरूपग्रहणं न करणीयम्, अर्थग्रहणं करणीयम् इत्यर्थः। जातरूपेभ्यः इति बहुवचन उल्लेखः। यदि केवलं स्वरूपस्य ग्रहणं करणीयं चेत् एकवचनं पर्याप्तं, जातरूपस्य इति। परन्तु अत्र जातरूपेभ्यः, जातरूपादिति वक्तव्यं, क्षम्यतां पञ्चमी, परन्तु अत्र जातरूपेभ्यः इति बहुवचने उक्तं। तस्मात् तस्य आशयः नाम अत्र स्वरूपग्रहणं न कर्तव्यम्, अत्र किं कर्तव्यम्, अर्थग्रहणं कर्तव्यम् इत्यर्थः। अर्थग्रहणं स्वीकर्तव्यम् इति सुवर्णार्थः भवति। तदेव बहुवचनात् पर्यायग्रहणम् इति, पर्यायशब्दानां ग्रहणं करणीयम् इत्यर्थः। पर्यायशब्दानां ग्रहणं करणीयम् इति आशयः। तर्हि
अत्र पर्यायशब्दानां ग्रहणं करणीयं चेत् तत्र पर्यायशब्दाः एते सर्वे पर्यायशब्दाः सन्ति। हाटकः, तापनीयः, सौवर्णः वा निष्कः इति। एते हाटकः इत्यपि सुवर्णमस्ति, तापनीयः तपनीयः अपि सुवर्णमस्ति, सुवर्णमस्ति इति बहुवचनात्। तर्हि तत्र सूत्रार्थ बहुवचनात् इति हाटक इति। तत्र किमपि नास्ति, जातरूपं सुवर्णं तद्वाचिभ्यः सूत्रार्थः अत्र दत्तः अस्ति। अत्र अस्ति जातरूपं सुवर्णं तत्वाचिभ्यः अण् स्यात् परिमाणे। अत्र परिमाणार्थः अपि अस्ति, परिमाणे विकारे गम्ये इत्यर्थः। अत्र परिमाणार्थेपि तस्य प्रयोगः भवति। परिमाणे, परिमाणार्थे विकारार्थे च। परिमाणार्थे यदा परिमाणं नाम तत्र यदा कॉइन्स् इत्यादिकं भवति खलु, तदेव तत्र उक्तं। पश्यतु, हाटकः इत्यादि। पश्यतु, हाटकस्य तपनीयस्य सुवर्णस्य वा निष्कपरिमाणो विकारः इत्यर्थः। निष्कपरिमाण, निष्क इति एकः कॉइन अस्ति। यदा वयम् इदानीं तोला इत्यादिकं वयं वदामः खलु, तर्हि पुरातनकालस्य एक कॉइन सिक्का निष्क इत्युच्यते। निष्क, तर्हि तद् निष्क एकः परिमाणः अस्ति। यदा वयं 1 ग्राम 2 ग्राम इत्यादिकं वदामः, तद्वत् पुरातनकालस्य एक किं वदामः परिमाणः अस्ति तत्। तर्हि निष्कपरिमाणकः विकारः कस्य? हाटकस्य तपनीयस्य सुवर्णस्य वा इति त्रयः शब्दाः पर्यायवाचिनः। हाटकस्य विकारः निष्कपरिमाणकः विकारः, तपनीयस्य निष्कपरिमाणकः विकारः, सुवर्णस्य निष्कपरिमाणकः विकारः इति तत्र एतेषु अर्थेषु तत्र विकार इत्युच्यते तत्र। तर्हि प्रथमं तु हाटक इति पश्यामः। हाटक इति पूर्वमेव तत्र आदिवृद्धिः अस्ति, तेन किमपि तत्र विशिष्य किमपि करणीयं नास्ति। हाटकः इति भवति। हाटकस्य इत्येव वक्तव्यं भवति। हाटकस्य विकारः इत्यर्थे हाटकशब्दाद् अण् प्रत्ययः भवति। हाटक इत्येव भवति, तत्र किमपि नवीनं किमपि न भवति। कारणं तद् आदिवृद्धिः तु पूर्वमेव अस्ति, तेन कारणेन हाटक इत्येव भवति। तपनीयः इति शब्दः भवति। तपनीयस्य विकारः तापनीयः इति भवति। तपनीयस्य विकारः तापनीयः इत्यर्थे पुनः किम् अस्ति? सुवर्णः इति शब्दः सौवर्णः इति भवति आदिवृद्धिः। अस्तु, एते सर्वे निष्कपर्याय इति अस्ति। सौवर्णः निष्कः, स्थापनीयः निष्कः अथवा हाटकः निष्कः इति। तत्र परिमाणे इति किमर्थम् इत्युक्तं, यत्र परिमाणार्थः भवति तत्रैव अयम् अण् प्रत्ययः भवति, अन्यत्र तु तथा नास्ति। यत्र परिमाणार्थः नास्ति तत्र तु नास्ति। यदा उदाहरणं हाटकमयी यष्टिः इति अस्ति। हाटकमयी यष्टिः इति, तत्र कोऽपि सुवर्णं स्थापयित्वा किमपि दण्डं करोति, यदा वाकिंग स्टिक् वा तादृशं किमपि करोति, तर्हि तत्र किं नास्ति, तत्र परिमाणवाची नास्ति सः। तेन कारणेन तत्र तु अण् प्रत्ययः न भवति। तदा वाकिंग स्टिक् वा किमपि भवति, तद् हाटकमयी यष्टिः इति भवति। तत्र मयट् प्रत्ययः भवति। तत्र तु एतत् नास्ति इत्यर्थः। तत्र किं भवति? वृद्धशरादित्यं वृद्धशरादिभ्यः इति सूत्रेण तत्र तु मयट् प्रत्ययः भवति। तत्पूर्वम् अस्माभिः पठितमस्ति नित्यं वृद्धशरादिभ्यः इति। कारणं तत्र हाटकशब्दः वृद्धसंज्ञकः अस्ति, तत्र आदिवृद्धिः अस्ति खलु, तत्र हा इति प्रथम
आदौ वृद्धिः अस्ति इति तत्र तत्र वृद्धसंज्ञा अस्ति, तेन नित्यं वृद्धिशरादिभ्यः इति सूत्रेण तत्र किं भवति, तत्र तु मैट् प्रत्ययः भवति, हाटकमयी इति तत्र स्त्रीलिङ्गे रूपं भवति यष्टि। प्राणिरचदादिभ्यो अन्य इति अग्रिमं सूत्रम्। प्राणिरचदादिभ्यो अण्, प्राणिरचद प्राणिवाचकशब्दाः, प्राणिवाचकशब्दाः, तदनन्तरं पुनः रजतं, रजतमिति अर्थे एतद् प्राणि अनन्तरं रजतम् इति शब्दद्वयं प्राणिवाची शब्दाः अनन्तरं किमस्ति रजतम् इति अर्थद्वये षष्ट्यन्त प्राणिवाची तथा रजदादिगणः अस्ति वो, रजदादिभ्यो इति अस्ति, रजतादिभ्यो इति अस्ति अन्यप्रत्ययः, रजतादिगणः अस्ति तत्र प्राणिरजतादिभ्यो अन्य इत्यत्र रजतादिगणः अस्ति। रजत सीस लोह उदुम्बर नीप दारु रूहीतक विभीतक पीतदारु तीव्रदारु त्रिकण्टक कंटकार एते शब्दाः तत्र किं भवति, रजतादिगणपठितशब्दाः भवन्ति। तर्हि एतेभ्यः शब्देभ्यः, प्राणिवाचकशब्देभ्यः, रजतादिगणपठितशब्देभ्यः च तस्य विकारः इत्यर्थे अन्यप्रत्ययः स्यात्, अन्यप्रत्ययः स्यात् इत्यर्थः। सूत्रार्थः अत्यन्तं स्पष्टः इति कृत्वा पुनः तस्मिन् विषये अधिकविवरणं न दत्तमस्ति, केवलम् उदाहरणं दत्तमस्ति। शुकस्य अवयवः वा विकारः इत्यर्थे किं भवति, प्राणिवाचकशब्दः अन्यप्रत्ययः, तर्हि किं रूपं, शौकम् इति रूपं भवति। शौकम्, शौकम् इत्युक्ते शुकस्य अवयवः वा विकारः। शुकस्य अवयवः वा विकारः इत्यर्थे किं भवति, शुकशब्दात् अन्यप्रत्ययः, तर्हि किं भवति शौकम्। अनन्तरं बकः, बकस्य अवयवः विकारो वा इत्यर्थे बाकम् इति रूपम्। अन्यप्रत्ययस्य इदानीं प्रक्रियां न वदामि, भवन्तः जानन्ति, आदिवृत्ति इत्यादिकम्। अस्तु, अग्रे पुनः किमस्ति, रजतस्य उदाहरणमस्ति राजतम् इति उदाहरणमस्ति। राजतम् इति उदाहरणं, रजतस्य विकारः, रजतस्य, रजतं नाम सिल्वर्, रजतस्य विकारः अवयवः वा इत्यर्थे रजतशब्दात् किं भवति, अण् प्रत्ययः भवति, अन्यप्रत्ययः भवति, तर्हि आदिवृद्धि इत्यादिकं भूत्वा राजतम् इति रूपं भवति। राजतम् इति रूपं भवति। ञितश्च तत्प्रत्ययात् इति अग्रिमं सूत्रम्। ञितश्च तत्प्रत्ययात् इति, ञितः च तत्प्रत्ययात् इति द्विपदं त्रिपदं सूत्रम्। ञितः च तत्प्रत्ययात् इति अन्य इति अनुवर्तते। अवयवे तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, सर्वं यथा पूर्वं भवति। अत्रापि अत्र वस्तुतः पूर्वोक्तनियमस्यैव किञ्चिदेवं तत्र पुनरपि विधिः क्रियते। अतिदेशवत् वा विधिसूत्रमेव अस्ति। ञित्
यः विकारावयव प्रत्ययः तदन्तात् अन्यस्यात् तयोरेव अर्थयोः इति किञ्चित् विचित्रप्रयोगः मयट् इत्यस्य अपवादः एषः। यदा यत्र पूर्वं येभ्यः शब्देभ्यः नित्त विकारावयव प्रत्ययः आगतः, नित् यकार यदा अन्य इत्यादि नित् प्रत्ययः यत्र श्यञ्जस्ति श्लञ्जस्ति इत्यादि भिन्न भिन्न प्रत्ययाः आगताः सन्ति, नित् ञकारः इत् भवति इति। ये नित् प्रत्ययाः विकारावयव प्रत्ययाः पूर्वम् आगताः तेभ्यः तदन्तेभ्यः शब्देभ्यः तदन्तात् अर्थात् पूर्वं विकारः वा अवयवः वा इत्यर्थे ये शब्दाः नित् प्रत्ययाः आगताः शब्दाः सन्ति, नित् प्रत्ययान्त शब्दाः भवन्ति, तेभ्यः अन्य प्रत्ययः भवति तयोरेव अर्थयोः। अर्थः भिन्नः नास्ति, अवयवः विकारः इत्यर्थे पुनरपि तत्र प्रत्ययः भवति इति अन्य प्रत्ययः भवति। तादृशरूपाणि अपि सन्ति। यदा यदा उदाहरणं पश्यतु, शामीलस्य अपत्यं शामीलम्, तथा प्रयोगः दृश्यते। तत्र शमी इति प्रयोगः, शमी इति अस्ति। शमी इत्यस्मात् किं भवति? श्लञ्। शमी इति सूत्रात् तत्र श्लञ् प्रत्ययः न पूर्वं वयं पठितवन्तः। शमी इत्यस्मात् श्लञ्, श्लञ् भवति चेत् शामीलम् इति शब्दः भवति। तर्हि शामीलम् इति शब्दः नित् प्रत्ययान्तः, नित् प्रत्ययान्तः, कारणं श्लञ् अस्ति, ञकारः इत्यस्ति तत्र श्लञ् प्रत्ययान्तः, नित् प्रत्ययान्तः। तर्हि तादृशशब्दात् पुनः शामीलस्य अवयवः इत्यर्थे पुनः अन्य प्रत्ययः भवति अनेन सूत्रेण। तर्हि तथा एवं तथा रूपाणि दृश्यन्ते। शामीलस्य तत्र नित् यः विकारावयव प्रत्ययः तदन्तात् अन्यस्यात् तयोरेव अर्थयोः इति सूत्रार्थः। नित् यः विकारावयवः प्रत्ययः यः विकारावयव प्रत्ययः नित् प्रत्ययः भवति तदन्तात् नित् प्रत्ययान्तात् अन्यस्यात् तयोरेव अर्थयोः, अर्थात् तौ एव अर्थौ तत्र तयोरेव अर्थयोः इति तत्र उक्तं। तत्र मयट् प्रत्ययः अपि तत्र भवितुमर्हति, परन्तु तस्य अपवादः एषः इति तत्र उक्तम्। कारणं तत्र आदिवृद्धिः अस्ति खलु तत्र शा इति, तर्हि तस्य एवं नित्यं वृद्ध इत्यस्य तत्र किं भवति अपवादः एषः इति। तत्र नितश्च तत्प्रत्ययात् इति, तयोः विकारावयवयोः प्रत्ययः तत्प्रत्ययः। सूत्रे तत्प्रत्ययः इति शब्दः अस्ति। तत्प्रत्ययः इति शब्दस्य विवरणं क्रियते अत्र। तयोः विकारावयवयोः प्रत्ययः तत्प्रत्ययः एवमस्ति। विकारावयवयोः प्रत्ययः तत्प्रत्ययः तथा अस्तु। विकारावयवयोरेव इत्यर्थः। विकार तस्मिन्नेव अर्थे तद् विशेषतया नोट् करणीयं, तस्मिन्नेव अर्थे पुनः अन्यप्रत्ययः भवति इति। पश्यतु, शम्याः विकारः अवयवो वा शामिलम् इति अस्ति। शम्याः विकारो अवयवो वा शामिलम् इति अस्ति। तत्र शम्याः श्लञ् इति सूत्रेण नित् अस्ति। तर्हि शामीलस्य विकारः अवयवो वा इत्यर्थे अनि शामीलं भवति इत्यर्थः। पश्यतु, पूर्णं मनोरमायां दत्तमस्ति। शम्याः श्लञ् इति सूत्रेण पूर्वं शमी इति सूत्रेण शामीलम् इति शब्दः अभवत्। शामीलस्य विकारः अवयवः इत्यर्थे पुनः अनेन सूत्रेण अनि पुनरपि तत्र प्रक्रिया भवति इति। शामीलमित्येव भवति, तत्र किमपि अन्यत् किमपि न भवति, कारणं तत्र आदिवृद्धिः तु अस्ति एव, तर्हि तत्र भवति इत्यर्थः।
नित्यं वृद्ध इति मयटः अपवादः वृद्धशरादिभ्यः न नित्यं वृद्धः इति मयटः अपवादः एवं तत्र अग्रिमम् एकम् उदाहरणमपि अस्ति तदस्ति किं तत्र एकम् इतोपि अस्ति खलु किं दाथित्थस्य विकारः पुनः दाधित्वम् इति दाधित्वं दाथित्थम् इति तत्पूर्वम् उक्तं तदेव सेम् समानं कपित्थस्य पुनः कापित्थं तत्र शमि तत्र एते शब्दाः अपि आगताः आसन् दाथित्थं कापित्थम् इति कपित्थस्य तत्र कपित्थम् इति शब्दः कपित्थस्य तत्र पूर्वं तत्र कपित्थशब्दात् अन्यप्रत्ययः आगतः आसीत् तर्हि ञित् प्रत्ययान्तः अस्ति सः तर्हि कापित्थशब्दः निष्पन्नः तस्मात् पुनः अन्यप्रत्यये पुनः कापित्थम् इति दाधित्थम् इत्यत्रापि एवमेवं तत्रापि अन्यप्रत्ययान्तः शब्दः ञित् अस्ति तर्हि एवं ञित् प्रत्ययान्त उदाहरणत्रयं तत्र दत्तमस्ति पश्यतु एतत् सर्वं मयटः अपवादः अन्यत्र यत्र किं भवति तत्र प्रत्युदाहरणमपि अस्ति यत्र ञित् नास्ति तत्र तु न भवति यदा ञित् प्रत्ययान्तशब्दानामेव अयं नियमः भवति अन्यत्र तु न भवति अन्यत्र न भवति इत्यस्य उदाहरणं प्रत्युदाहरणं दत्तं बैल्वमयम् इति अस्ति बिल्लशब्दः बिल्लशब्दस्य अवयवः इत्यर्थे बिल्लस्य अवयवः इत्यर्थे किं भवति बिल्लशब्दात् मयट् भवति बैल्वमयम् तत्र अन्यप्रत्ययः नास्ति तेन कारणेन तत्र किं नास्ति तत्र एतत् न भवति इत्याशयः महाभाष्ये एतस्य सूत्रविषये प्रत्याख्यानमस्ति अर्थात् एतादृशस्य आवश्यकता नास्ति इति महाभाष्यकारस्य अरुचि अर्थात् एकस्मिन्नेव अर्थे पुनः एकवारं प्रत्ययः आगतः तदनन्तरं पुनः तस्मिन्नेव अथवा तयोरेव अर्थयोः पुनः अपि प्रत्ययः इति वस्तुतः तस्य अरुचिं महाभाष्यकारः दर्शितवान् अस्ति तत्र अनन्तरं महाभाष्ये एतस्य सूत्रस्य किं कृतं प्रत्याख्यानं कृतमस्ति एतस्य सूत्रस्य आवश्यकता नास्ति इति भाष्यमतम् पुनः तत्र एवं एतादृशे अर्थे शब्दद्वयस्य आवश्यकता नास्ति वा सूत्रद्वयस्य आवश्यकता नास्ति अग्रे गच्छामः क्रीतवत् परिमाणात् इति अस्ति क्रीतवत् परिमाणात् क्रीतवत् परिमाणात् क्रीतवत् परिमाणात् इति अस्ति अग्रिमं सूत्रम् तत्र किमस्ति अग्रे एकं सूत्रम् आयाति प्राग्वहतेष्ठक् इति एकं सूत्रमस्ति अग्रिमे प्रकरणे प्राग्वहतेष्ठक् इति एकया दृष्ट्या अतिदेशसूत्रमस्ति एतत् तत्र प्राग्वहतीयप्रकरणे इदानीं पेज् 2-3 अग्रे गच्छति चेत् अग्रिमप्रकरणस्य आरम्भः भवति प्राग्वहतीयप्रकरणं तत्र आरम्भे सूत्रमस्ति प्राग्वहतेष्ठक् इति सूत्रमस्ति तद् वस्तुतः क्रीतार्थे भवन्ति तत्र प्रत्ययः क्रीत तेन क्रीतम् इत्यर्थे तत्र प्रत्ययाः भवन्ति अग्रे तर्हि तस्मिन् प्रकरणे क्रीतार्थे ये प्रत्ययाः येन उपाधिना परिमाणाद् विहिताः ते अत्र
किं भवति तथैव विकारे अतिदिश्यन्ते इति उक्तं। तत्र प्राग् प्राग् प्राग्वहदेष्ठक् इत्यारभ्य प्राग्वहते इति आरभ्य अग्रे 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 क्रीतार्थे तेन क्रीतम् इति एतेन तेन परिमाणात् क्रीतम् इति वा एवं भिन्न भिन्न तत्र अर्थे क्रीतम् इत्यर्थे ये प्रत्ययाः तत्र पूर्वं प्रतिपादिताः प्राग्वहतेः ष्ठक् इत्यारभ्य क्रीतं तेन क्रीतं क्रीतार्थे ये प्रत्ययाः विहिताः ते सर्वे प्रत्ययाः किं भवति विकारार्थे अवयवार्थे अपि भवन्ति इति सूत्रस्य आशयः सूत्रस्य अर्थः एषः अतिदेशसूत्रः अर्थात् क्रीतार्थे विहितेषु प्रत्ययेषु विकारावयव अर्थयोः अतिदेशः क्रियते अत्र अतिदेशः क्रियते अयम् इदम् अतिदेशसूत्रम् इति अणादीनाम् अपवादः पूर्वोक्त यदा अस्माकम् इदानीं पर्यन्तम् औत्सर्गिक अण् चलति तद् अणादीनाम् अपवादः इति निष्केण क्रीतं नैष्किकम् इति अर्थे तत्र अण् प्रत्ययः भवति निष्केण क्रीतं नैष्किकम् इत्यर्थे तेन क्रीतम् इत्यर्थे अण् ठक् प्रत्ययः भवति तस्मिन्नेव तदे स एव प्रत्ययः कथं भवति एवं निष्कस्य विकारोऽपि नैष्किकः अर्थात् शब्दः एकः प्रत्ययः अपि एकः अर्थः द्विधा किं भवति निष्केण क्रीतमपि नैष्किकं भवति एवमेवं निष्कस्य विकारोऽपि नैष्किकं भवति निष्कस्य विकारोऽपि नैष्किकं भवति इति ठक् प्रत्ययः भवति तत्र तेन क्रीतम् इति सूत्रेण तत्र किं भवति ठक् प्रत्ययः निष्कशब्दः निष्कशब्दात् किं भवति तेन क्रीतम् इति ठक् प्रत्ययः भवति तत्र सस्यैव प्रत्ययस्य अनेन सूत्रेण विकार अवयवार्थः भवति अतिदिश्यते तर्हि निष्कस्य अवयवः विकारः वा इत्यर्थे ठक् प्रत्यये किं भवति तत्र इक आदेशः भवति इक आदेशः भवति इक आदेशः भवति चेत् निष्क इक अनन्तरं पुनः नैष्किक इति रूपं भवति आदिवृद्धि इति च इति आदिवृद्धि नैष्किक इति रूपं भवति निष्केण क्रीतं नैष्किकम् एवं निष्कस्य विकारोऽपि नैष्किकः शतस्य विकारः शत्यः शतिकः इति रूपद्वयम् तत्र अग्रे सूत्रं भवति शतशब्दात् यत् प्रत्ययः भवति तेन क्रीतम् इत्यर्थे तत्र 5121 शताच्च ठन्यतावशते इति एकं सूत्रम् ठन्यतौ तत्र ठन्यत् तत्र एकवारं तत्र सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति अग्रे अस्ति तदिदानीं सूत्रसङ्ख्या एकवारं पश्यामः कुत्रापि अस्मिन्नेव प्रकरणे अस्ति प्राक् किं वदति प्राक् वहतीय प्रकरणे एकनिमेषः इदानीं किञ्चित् द्रष्टव्यं भवति तत्र अस्ति अग्रे पेज् नम्बर् इदानीम् अहं वक्तुं स्मरणं नास्ति अर्हीय प्रकरण अस्ति अस्ति वा अर्हीय प्रकरणे अस्ति वा कुत्रचित् अस्ति अग्रे अर्हीय प्रकरणे तत्रैव पञ्चम अध्यायस्य रैट् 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 प्राग्वहदेष्ठन्य इति तत्र तस्मिन् रैट् रैट्
सूत्रसङ्ख्या का अस्ति? 1686 5121 1686 Right. शता च टन्यतावशते इति शतात् च ठन्यतौ अशते इति अस्ति। तत्र अस्तु सौ अभिधेयः भवति। तत्र किं भवति? शतम् इति अभिधेयः